अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। इदानीम् अस्माकं विषयः शब्दोत्पत्ति विषये अस्माकं चर्चा चलति। तत्र वयं जानीमः शब्दविषयकं श्लोक एक तत्र 100 आरभ्य 12 पर्यन्तं शब्दविषये मतभेदः मतत्रयं तत्र शिक्षाकारस्य मतं जैनानां मतं तथा महाभाष्यकारस्य मतं च तत्र उक्तं। तत्र अहम् उक्तवान् आसम् तद्दिने भवन्तः कदाचित् स्मरणे भवति दर्शनभेदः भवति इति उक्तं। तत्र केचन उक्तवन्तः शब्दम् अणोः परिणामः अस्ति इति, केचन उक्तवन्तः वायोः परिणतिः अस्ति इति। सिद्धान्ति मतमस्ति ज्ञानस्य परिणामः अस्ति शब्दरूपेण, ज्ञानस्य परिणामः शब्दः इति सिद्धान्तीनां तत्र मतमस्ति। तदर्थं वयं तत्र काचन एका कारिका तत्र अस्माभिः पठिता। वायोरणूनां ज्ञानस्य शब्दत्वापत्तिरिष्यते कश्चित् दर्शनभेदोऽत्र प्रवादेषु अनवस्थितः इति। तर्हि तन्मतत्रयम् उपस्थापितं। तत्र मतत्रयस्य उपस्थापनानन्तरं तत्र किमस्ति इदानीम् अग्रे तस्य प्रथमं तत्र अहं तद्दिने उक्तवान्, भवन्तः कदाचित् स्मरेत्, तत्र प्रथमकारिकाद्वयं तत्र 108 अनन्तरं 109 इति द्वयं तत्र किम् अस्ति तत्र एतस्मिन् विषये प्रतिपादयति। कस्मिन् विषये? वायोः शब्दत्वं, वायुः शब्दत्वं प्रतिपद्यते इति विषये तत्र भवति, तत्र चर्चाविषयः भवति। तर्हि वायोः परिणामः इति विषये तत्र कारिकाद्वयं तस्मिन् विषये चर्चाविषयः भवति। तर्हि वयं तत्र वायुः शब्दरूपेण कथं परिणमति, तस्य का प्रक्रिया अस्ति इति शिक्षाकाराभिमतां वायोः शब्दभावापत्तिम् आह तदेव अवतारिकां पश्यतु। शिक्षकाराभिमतां तत्र वायोः शब्दत्वम् इति तत्र चर्चायाः विषयः। तद् वस्तुतः तत्र कारिकाद्वयमस्ति। पठामः कारिकाम्, अनन्तरं वयम् अग्रे विवरणं कुर्मः। पठामि अहम्। लब्धक्रियप्रयत्नेन वक्तुरिच्छानुवर्तिना स्थानेष्वपि हतो वायु शब्दत्वं प्रतिपद्यते। पुनरेकवारं तत्र लब्धक्रियप्रयत्नेन वक्तुरिच्छानुवर्तिना स्थानेष्वपि हतो वायुः शब्दत्वं प्रतिपद्यते। तत्र एवमस्ति, लब्धक्रियः प्रयत्नेन
वक्तुः इच्छानुवर्तिना स्थानेषु अभिहतः वायुः शब्दत्वं प्रतिपद्यते इति पदच्छेदः। लब्धक्रियः प्रयत्नेन वक्तुः इच्छानुवर्तिना स्थानेषु अभिहतो वायुः शब्दत्वं प्रतिपद्यते इति। तत्र वक्तुः इच्छानुवर्तिना इति यः शब्दप्रयोग इच्छया वक्तुः वक्ता भवति, यः शब्दस्य प्रयोगं करोति सः वक्ता, तस्य इच्छानुवर्तिना अर्थात् शब्दप्रयोग इच्छया उत्पन्नेन इत्यर्थः। शब्दप्रयोग इच्छया उत्पन्नेन इति इच्छानुवर्तिना इत्युक्ते वक्तुः शब्दप्रयोग इच्छया अर्थात् कोऽपि वक्ता अहं किञ्चित् शब्दं करोमि, किमपि वक्तुम् इच्छामि इति तस्य मनसि इच्छा भवति, तथा भवति, इच्छा भवति। तत्र वयं पाणिनीयशिक्षायामपि एतत् वयं पठितवन्तः। तत्र पाणिनीयशिक्षायाः तत्र श्लोकेपि एवमेव अस्ति, वक्तुः इच्छानुसारं तद् एवम् अग्रे गच्छति इत्यर्थः। तत्र तदनन्तरं किं भवति, तत्र शब्दप्रयोगे इच्छया उत्पन्नेन प्रयत्नेन इति प्रयत्नेन लब्ध तत्र प्रयत्नः भवति। वक्ता प्रथमं तस्य इच्छा, इच्छानुवर्तिना प्रयत्नेन, इच्छानुवर्ति प्रयत्नः। कीदृशी इच्छा? शब्दप्रयोगे इच्छा। शब्दप्रयोगे इच्छया शब्दप्रयोगे इच्छा भवति, तदर्थं प्रयत्नः उत्पन्नः भवति। तर्हि शब्दप्रयोगे इच्छया उत्पन्नेन प्रयत्नेन लब्धक्रियः अर्थात् कार्यक्षमः भवति, अर्थात् लब्धक्रियः भवति, तत्र क्रियां कर्तुम् अवसरं प्राप्नोति। लब्धक्रियः वायुः, यदा वायुः तु नाभौ तिष्ठति, नाभौ तिष्ठति, तदनन्तरं पुनः ततः तत्र किं भवति, तत्र एवमस्ति खलु, मनो अभिहितकायाग्नि प्राणमुदीरयति स नाभेरुद्यन् मूर्धन्यो अभिहतो पुनरुद्यता मरुता अभिगण्यमान ध्वनिः सम्पद्यते इति इति कुत्रचित् शिक्षाग्रन्थस्य वायुः कोष्ठस्थानम् अनुप्रदानम् आपद्यते स कण्ठगतः श्वासदां नाददां वा इति। तत्र पश्यतु, शिक्षाग्रन्थस्य वाक्यमेव यत्र दत्तमस्ति तद् एवं भवति। तत्र लब्धक्रियः भवति, वायुः तावत्पर्यन्तं निश्चलः भवति, यदा वक्तुः प्रयत्नः भवति तदा वायुः लब्धक्रियः भवति, अर्थात् सः कार्यक्षमः भवति। तस्य अग्रे कार्यं कर्तुं एतत् प्रयत्नेन प्राणवायौ क्रिया उत्पन्ना भवति, लब्धक्रियः भवति। लब्धक्रियः भवति चेत् तत्र किं भवति, वायुः भवति स्थानेषु अभिहतः सन्, सन्निधि नास्ति, तत्र सन्निधि अस्माभिः योजनीयम्। स्थानेषु अभिहतः सन्, तत्र कीदृशेषु स्थानेषु? कण्ठताल्वादि स्थानेषु इत्यर्थः। तर्हि तत्र वक्तुः इच्छया किं भवति, तस्य प्रयत्नः आरभते चेत् तत्र वायुः भवति, स वायुः क्रियाप्रेरणां प्राप्नोति, लब्धक्रियाः भवति। तर्हि लब्धक्रियः भूत्वा तत्र किं भवति, लब्धक्रियः भूत्वा उपरि उपरि आगच्छति स वायुः, तद् किं भवति, पुनः स्थानेषु अभिहतः भवति, स्थानेषु अभिहतः भवति, स्थानेषु तस्य भिन्नभिन्नस्थानेषु तस्य स्पर्शः भवति, संयोगविभागः भवति। वायोः कण्ठ ताल्वादि स्थानेषु संयोगविभागः भवति, संयोगविभागः भूत्वा तत्र स्पर्शः भवति, कण्ठे स्पर्शः भवति, तालौ स्पर्शः भवति, ओष्ठे स्पर्शः भवति, यत्र कुत्रापि संयोगविभागाभ्याम् इति भवति। तत्र किं भवति, पुनः शब्दत्वं प्रतिपद्यते, शब्दरूपेण परिणमति इति अर्थः। वायुः एवं कण्ठताल्वादि स्थानेषु अभिगतः भूत्वा शब्दरूपेण परिणमते इति शब्दत्वं प्रतिपद्यते। शब्दत्वं प्रतिपद्यते इत्युक्ते शब्दभावं प्राप्नोति इत्यर्थः। सरलः श्लोकः, तत्र बहु विवरणं किमपि नास्ति,
अनन्तरं वयं पाणिनीयशिक्षां पठितवन्तः। शिक्षाग्रन्थे तु एतत् सर्वं तत्र उक्तमस्ति। भवन्तः अनन्तरमपि द्रष्टुं शक्नुवन्ति तत्र कथं शब्दस्य उत्पत्तिः भवति इति विषये। तत्र कस्यचित् शिक्षाग्रन्थस्य एकं वाक्यं तत्र दत्तमस्ति, वायुः कोष्ठस्थानम् अनुप्रदानम् आपद्यते स कण्ठगतः श्वासतां नादतां वा इति। अथवा मनोऽभिगतः कायाग्निः प्राणम् उदीरयति स नाभेरुद्यन् मूर्धन्यभिहतः पुनरुद्यता मरुता अभिगन्यमानः ध्वनिः सम्पद्यते इति। एतत् सर्वं भिन्न शिक्षाग्रन्थेषु उक्तमस्ति। अन्ततो गत्वा अर्थः कः, मनसि इच्छा भवति वक्तुः अहं शब्दं करोमि इति, तदाधारेण तस्य प्रयत्नः आरभते। प्रयत्नस्य आरम्भः भवति चेत् तस्य नाभितः लब्धक्रियः वायुः भिन्नभिन्नस्थानेषु अभिहतः भूत्वा तत्र शब्दरूपेण परिणमति इति तस्य आशयः। तर्हि एकस्य वाचः तत्र उच्चारणकाले तस्य प्रयत्नेन वायुः चलनात्मकः भवति। चलनात्मकः वायुः कण्ठतालवादिस्थानेषु आवश्यकताम् अनुसृत्य अवश्यशक्त्या तत्र स्पर्शं कृत्वा शब्दरूपेण तद् बहिरागच्छति इत्यर्थः। एवं तत्र वायुः शब्दपरिणामरूपेण तत्र परिवर्तते इति शुक्लयजुर्वेदेपि तदुक्तमस्ति। वायुः खात् इति पश्यन्तु। तत्र वायुः खात्, कुतः वायुः खात् इति। वायुः आकाशात् उत्पन्नः भवति, स्पेस्तः वायुः आकाशात् उत्पन्नः भवति। शब्दः तत्, सः वायुः शब्दः भवति। संकरोपहितः भवति इत्युक्ते संकरोपहितः भवति इत्युक्ते भिन्नभिन्नकरणेषु तस्य स्पर्शः भूत्वा संकरोपहितः भवति। संघातादीन् वाक्, अनन्तरं ते शब्दाः मिलित्वा तत्र शब्दरूपेण परिणतः वायुः वाग्रूपेण भवति इत्यर्थः। तर्हि तत्र तन्मन्त्रमपि तत्र द्रष्टुं शक्यते। वायुः खात्, शब्दः तत्, संकरोपहितः, तदनन्तरं पुनः तत्र अपरमस्ति किं, संघातादीन् वाक् इति। संकरोपहितः संघातादीन् वाक् इति तत्र यदि तत्र एतद् विवरणं तत्र दत्तमस्ति। सूत्रचतुष्टयमस्ति। शब्दी तत्र एकस्य सूत्रस्य विवरणमपि अस्ति, पश्यतु। वायुः शब्दस्य कारणं, स च खाद् इत्युक्ते आकाशात् उत्पद्यते इत्युक्त्वा वायोः परिणामः शब्दः इति स्पष्टयितुं शब्दस्तत् इति सूत्रान्तरम् उक्तं। शब्दः तदात्मकः वायुआत्मकः इति तदर्थः। अनन्तरं यदि वायुआत्मकः शब्दः तर्हि वायोः संगतत्वात् सर्वत्र शब्दोपलब्धिः स्यात् इत्याशङ्क्य। अर्थात् वायुः शब्दः, तर्हि यत्र यत्र वायुः शब्दः चेत् वायुः सर्वगतः अस्ति, सर्वत्र गच्छति। तर्हि वायुः सर्वगतः अस्ति चेत् सर्वत्र शब्दोपलब्धिः भवेत्। परन्तु भवति संकरोपहितः, सर्वत्र न गच्छति। तद् किं भवति, करणानि, तत्र करणानि, कराः समीचीनाः, कराः संकराः, सम्यक् करणैः इत्यर्थः। संकर इत्युक्ते अत्र सम्यक् करणैः उपहितः वायुः वेणुशङ्खादिभिः शब्दी भवति इति तदर्थः। भिन्नभिन्नरूपेण तद् बहिरागच्छति इत्यर्थः। शब्दी भवति इत्युक्त्वा शब्दस्य वायुपरिणामत्वं स्फुटीकृतं। ततः किमस्ति, तत्र संघातादीन् वाक् इति उक्तमिति सूत्रेण शब्दीभूतस्य वायोः वर्णभावापत्तिः उक्ता, वर्णरूपेण तत् परिणतः भवति इति। संघातः पुरुषप्रयत्नः, बाह्यान्तरलक्षणः इति तादृशरूपेण तत्र एतस्य शब्दरूपेण परिवर्तनं भवति इति परिणामः भवति इत्यर्थः। वायोः परिणामः शब्दः इति एतेषां मतम्। एतत् वस्तुतः सर्वेषु शिक्षाग्रन्थेषु एतदेव मतमस्ति। सर्वत्र सर्वशिक्षाग्रन्थानां मतम् एकमेव अस्ति इति तस्य आशयः। तर्हि वाग्रूपेण परिवर्तते। तदनन्तरं पुनः तत्र
तावदेव तस्मिन् विषये वक्तव्यमस्ति मन्ये। कारणं तदनन्तरं तत् सामान्यं तत्र विवरणं सर्वम् आगतमस्ति। पश्यन्तु भवन्तः, पश्यामि पुनरेकवारम् अन्वयप्रकारं वदामि। यदि कस्यापि संशयः अस्ति चेत् भवन्तः अन्म्यूट् कृत्वा मां प्रष्टुं शक्नुवन्ति। लब्ध वक्तुः इच्छानुवर्तिना प्रयत्नेन लब्धक्रियः वायुः स्थानेषु अभिहतः सन् शब्दत्वं प्रतिपद्यते। क्लियर प्रोसेस उक्तं, स्पष्टमस्ति। वक्ता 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 तस्य इच्छा अनुगुणं प्रयत्नः भवति। तेन प्रयत्नेन वायुः लब्धक्रियः भवति, अर्थात् तस्य प्रेरणा भवति प्रवृत्तिनिमित्तं। तदनन्तरं स वायुः पुनः बहिरायाति। तत्र भिन्नभिन्नकण्ठताल्वादिस्थानेषु अभिहतः भवति। अभिहतः भूत्वा स्थानेषु अभिहतः सन् शब्दत्वं प्रतिपद्यते इति तस्य आशयः। तावदेव तस्य विवरणं करणीयमस्ति। ततोपि अधिकं तस्य विवरणं कर्तुं किमपि नास्ति। वक्तुः इच्छानुवर्तिना प्रयत्नेन लब्धक्रियः वायुः स्थानेषु अभिहतः भूत्वा तत्र किं भवति, वायु शब्दत्वं प्रतिपद्यते इति उक्तं। शब्दत्वं प्रतिपद्यते इति उक्तं। तावदेव अस्ति। यदि कस्यापि संशयः अस्ति भवन्तः प्रष्टुं शक्नुवन्ति, अन्यथा वयम् अग्रे गच्छामः। अस्तु, पठामि। लब्धक्रियप्रयत्नेन वक्तुरिच्छानुवर्तिना स्थानेष्वभिहतो वायुः शब्दत्वं प्रतिपद्यते। पश्यतु, इदानीम् अग्रिमः विषयः अस्ति तत्र। इदानीम् एतस्मिन् विषये एव अग्रे पुनः चर्चा अस्ति। तत्र एवम् अस्ति, द्रव्याणां विषये एवमस्ति। द्रव्याणि प्रकारद्वयमस्ति। द्रव्याणां प्रकारद्वयम्। एकं तु सप्रतिकम् इत्युच्यते, अपरं तु अप्रतिकम् इत्युच्यते। सप्रतिकम् इत्युच्यते, अप्रतिकम् इत्युच्यते। यदा सप्रतिकम् इत्युक्ते तस्य आशयः अस्ति परस्पर आघातः भवति, द्रव्याणां परस्पर आघातः भवति इत्यर्थः। तद् सप्रतिकम् इत्युच्यते। अप्रतिकम् इति तत्र अन्यद्रव्याणां स्थितिम् अनुकूलयति इति अप्रतिकद्रव्याणि। अन्यद्रव्याणां स्थितिः तन्निल् स्वयं विरोधः भवति चेत् सप्रतिकम् इति भवति। यदा यदा उदाहरणाय यदा आकाशः इति आकाशादेः इति अप्रतिकद्रव्यमस्ति। अप्रतिकद्रव्यम् इत्युक्ते यदा यदा लक्षणमस्ति तस्य, भवतां पुस्तके अपि तत्र अतः दत्तमस्ति, एकवारं द्रष्टुं शक्नुवन्ति। एकनिमेषः। पश्यतु, द्विविधं द्रव्यम् इति अस्ति। सप्रतिकम् अप्रतिकं च। पश्यतु, अत्र अस्ति सप्रतिकम् अप्रतिकं च। सप्रतिकं स्व आश्रये द्रव्यान्तरस्थितिविरोधी, यथा पृथ्वी जल तेजांसि। अप्रतिकद्रव्याणि नाम, सप्रतिकद्रव्याणि नाम पृथ्वी अस्ति, जलमस्ति, तेजः अस्ति। अप्रतिकानि अन्यानि वायुवादीनि इति तेषाम् एवमस्ति। यदा संयोगविभागः सप्रतिकद्रव्येषु भवति, अप्रतिकद्रव्येषु संयोगविभागः न भवति। किं भवति? भूमौ संयोगविभागः भवति, जले संयोगविभागः भवति,
तेजः इतः तत्र ततः अत्र इति संयोगविभागः भवति। भौतिकद्रव्येषु वायु गन्ध इत्यादि अस्ति खलु, तत् अप्रतिकग्रन्थः अप्रतिकः अस्ति। अप्रतिकसंयोगविभागः न भवति। कारण वायु एवं घण्टशः इति कर्तुं वयं न शक्नुमः, गन्धः खण्डशः इति वयं कर्तुं न शक्नुमः, कारण तत्र वियोगः नास्ति, वियोगः नास्ति वायोः, कारण तद् एकदा भवति। यदा पृथिवी इति तदा नास्ति, घटस्य भागद्वयं कर्तुं शक्नुमः वयम्, अथवा जलम् इति एकं जलम् एवं ततः भिन्न भिन्न भिन्नम् एवं कर्तुं वयं शक्नुमः, किञ्चित् किञ्चित् इतस्ततः। ते सर्वे द्रव्याणि भवन्ति, परन्तु वायुः तु अप्रतिकद्रव्यमस्ति इति विषयः। तर्हि द्रव्यं द्विविधं, सप्रतिकम् अप्रतिकं च। सप्रतिकं स्व आश्रये द्रव्यान्तरस्थितिविरोधी यदा पृथ्वी जल तेजांसि, अप्रतिकानि वायुआदीनि। तर्हि अप्रतिकद्रव्यमस्ति वायुः, तर्हि अप्रतिकद्रव्यभागः भवति इति प्रश्नः। तत् कथं तेन संयोगविभागाभ्यां शब्दपरिणतिः इति प्रश्नः। कारण तस्य संयोगविभागः कथं भवति इति प्रश्नः तस्य। अनन्तरं संयोग अप्रतिकद्रव्यम् अस्ति तस्य, तर्हि तस्य संयोगविभागः तु न भवितुमर्हति, तत्तु सप्रतिकद्रव्येषु भवति। अप्रतिकद्रव्येषु संयोगविभागादयः न भवितुमर्हति। तर्हि कथं अप्रतिकद्रव्यस्य वायोः संयोगविभागाभ्यां शब्दपरिणतिः भवति इति प्रश्नः अत्र उत्पद्यते। तस्य सः विषयः अस्माकम् अत्र चर्चायाः विषयः। तदेव तत्र उक्तं, ननु सप्रतिकद्रव्यस्य पृथिव्यादेः संयोगात् विभाग उत्पत्तिः दृष्टा, न अप्रतिकद्रव्यस्य आकाशादेः इति। अप्रतिकद्रव्यस्य वायोः कण्ठताल्वादिषु यः संयोगः तस्य विभागजनकता न संभवति, ततश्च कण्ठताल्वादेः संयोगेन विभागमुत्पाद्य शब्दभावेन परिणमता इत्यायुक्तम् इति पूर्वपक्षः। अर्थात सप्रतिकद्रव्यस्य पृथिव्यादेः संयोगात् प्रथमं संयोगः अस्ति, तेषां संयोगः यत्र अस्ति तत्र विभागोत्पत्तिरपि भवति, परन्तु अप्रतिकद्रव्यस्य आकाशस्य कुत्र संयोगः अस्ति? आकाशस्य संयोगः वा विभागः वा नास्ति। तर्हि वायोः एवमेवं अप्रतिकद्रव्यस्य वायोः कण्ठताल्वादिषु यः संयोगः तस्य पुनः विभागजनकतः प्रथमं संयोगः, तदनन्तरं वायोः विभागजनकता न संभवति। ततश्च वायुः कण्ठताल्वादेः संयोगेन विभागमुत्पाद्य शब्दभावेन परिणमता इति। तत्र एतदेव अहं पठन् अस्मि, एतत् पैराग्राफ् महत्वपूर्णमस्ति। संयोगः तस्य विभागजनकता, तदनन्तरं ततश्च वायुः कण्ठताल्वादि संयोगेन विभागमुत्पाद्य शब्दभावेन परिणमते इति। यस्य संयोगविभागः भवितुं नार्हति, कथं पुनः तस्य संयोगविभागेन शब्दपरिणतिः इति प्रश्नः, परिणामः इति प्रश्नः। वायु अप्रतिकद्रव्यं, तस्य संयोगविभागः इति तु न भवति, तर्हि तस्य पुनः कथं संयोगविभागाभ्यां शब्दरूपेण परिणामः इति प्रश्नः अस्ति। तस्य प्रश्नस्य उत्तरम् अग्रिमकारिका, एतस्मिन् श्लोके तस्य उत्तरम् उच्यते। तस्मिन् विषये इदानीम् अग्रिमः श्लोकः। अयं विषयः अपि वायोः परिणामः शब्दः इति विषये द्वितीया कारिका एवं कारिकाद्वयं तस्मिन् विषये अस्ति। पठामः, पठित्वा विवरणं कुर्मः। तस्य कारणसामर्थ्यात् विवेकप्रचयधर्मणः सन्निपाताद् विभज्यन्ते तारवत्योऽपि मूर्तयः।
पुनरेकवारं पश्यामः। तस्य कारणसामर्थ्यात् तस्य तस्य कारणसामर्थ्यात् कारणसामर्थ्यात् वेगप्रचयधर्मणः वेगप्रचयधर्मणः सन्निपाताद् विभज्यन्ते सन्निपाताद् विभज्यन्ते सारवत्योऽपि मूर्तयः। सारवत्योऽपि मूर्तयः। एतस्य कारिकायाः अवतारिका किञ्चित् दीर्घा अस्ति, परन्तु कारिकायाः अर्थः तु सरलः अस्ति। तस्य कारणसामर्थ्यात् वेगप्रचयधर्मणः सन्निपातात् विभज्यन्ते सारवत्योऽपि मूर्तयः इति अस्ति। तस्य कारणसामर्थ्यात् वेगप्रचयधर्मणः सन्निपातात् विभज्यन्ते सारवत्योऽपि मूर्तयः। वेगप्रचयधर्मणः इति आरम्भः। वेगप्रचयधर्मणः कीदृशः धर्मः अस्ति? तस्य वेगप्रचयकारणमस्ति। वेगः वेगः नाम संस्कारविशेषः। तस्य अतिवेगेन तच्चलितुं शक्नोति इति वेगप्रचयः इति अपरस्य कस्यापि अपरं कमपि वस्तुविशेषं सः शिथिलीकर्तुमपि शक्नोति। शिथिलः नाम संयोगः। अर्थात् तस्य वायोः नाम वेगप्रचयधर्मः अस्ति। वायोः धर्मः वेगप्रचयधर्मः। तदेव वेगप्रचयधर्मणः वायोः इति। वायोः इत्यस्य विशेषणमस्ति वेगप्रचयधर्मणः इति। वायोः धर्मः कीदृशधर्मः अस्ति तस्य? तत्र पश्यतु, वेगप्रचयधर्मणः इति। वेगः नाम वेगः भवन्तः जानन्ति, संस्कारविशेषः। प्रचयः शिथिलः संयोगः। तौ धर्मौ यस्य तस्य वेगप्रचयधर्मणः इति। अर्थात् धर्मद्वयं वायौ वर्तते। किं किम्? एकं तु वेगः, अपरं तु प्रचयः। तर्हि वेगः अपि तस्य धर्मः अस्ति, प्रचयः अपि तस्य धर्मः अस्ति। वेगः नाम वेगेन चलितुं शक्तिः, अपरन्तु अपरं वस्तुविशेषं शिथिलं कर्तुं शक्तिः। तादृश कारणसामर्थ्यात् वेगप्रचयधर्मणः वायोः इति तत्र नास्ति। वायोः इति अस्माभिः तत्र योजनीयं। कारणं तद् वायोः इत्यस्य विशेषणं। वेगप्रचयधर्मः का अस्ति? वेगप्रचयधर्मः अस्ति वायुः। तर्हि वायोः इत्यर्थः वेगप्रचयधर्मणः इति षष्ठी एकवचनं। तर्हि वेगप्रचयधर्मणः वायोः कारणसामर्थ्यात्, कारणस्य सामर्थ्येन, अर्थात् तस्य वेगप्रचयधर्मणः तस्य सामर्थ्यात्, वेगप्रचयधर्मणः कारणस्य, कारणमिति वायु तत्र, अर्थात् वेगप्रचयधर्मणः कारणसामर्थ्यात् इति। कारणस्य सामर्थ्यात् इति। कारणस्य सामर्थ्यात् इत्युक्ते कारणं नाम वायुः। तर्हि वायोः सामर्थ्यात् इत्यर्थः। वेगप्रचयधर्मणः वायोः कारणसामर्थ्यात् किं भवितुमर्हति? अत्र संयोगविभागः न, सारवत्योऽपि मूर्तयः। सारवत्योऽपि
किञ्चित् समस्या जाता। दृश्यते वा पुस्तकम्? आम् दृश्यते। हरि ओम्। आम् दृश्यते। अस्तु। तर्हि सारवत्योऽपि मूर्तयः। सारवत्योऽपि मूर्तयः इत्युक्ते पर्वतवृक्षादयः इत्यर्थः। सारवत्योऽपि मूर्तयः अर्थात् दृढरूपेण ये तिष्ठन्ति, पर्वतः भवतु, वृक्षाः भवन्तु, ते अपि इत्यर्थः। सारवत्योऽपि इत्युक्ते सारवत्यः अपि अर्थात् ते अत्यन्त महत्त्वभूताः पर्वतवृक्षादयः अपि किं भवन्ति? विभज्यन्ते। विभज्यन्ते इत्युक्ते तस्य ते विभक्ताः भवन्ति इत्यर्थः। विभक्ताः भवन्ति इत्यर्थः। अर्थात् वेगप्रचयधर्मणः वायोः कारणसामर्थ्यात् वायोः कारणसामर्थ्यात् तस्य वायोः सन्निपातात् तस्य वायोः तर्हि वयं किञ्चित् भिन्नरूपेण तस्य अन्वयं कर्तुं प्रयत्नं कुर्मः। कारणसामर्थ्यात् वेगप्रचयधर्मणः वायोः सन्निपातात् सारवत्योऽपि मूर्तयः विभज्यन्ते इति। कारणसामर्थ्यात्, कारणस्य सामर्थ्यात्, कारणं नाम वायु, तस्य सामर्थ्यात् कीदृशधर्मः अस्ति? सः वेगप्रचयधर्मः अस्ति। तर्हि कारणसामर्थ्यात् वेगप्रचयधर्मणः उभयमपि कर्तुं शक्यते। वेगप्रचयधर्मणः कारणसामर्थ्यात् वायोः सन्निपातात् इत्युक्ते संयोगात् इत्यर्थः। सन्निपातात् इत्युक्ते संयोगात् इत्यर्थः। तर्हि संयोगात् सारवत्योऽपि मूर्तयः पर्वतवृक्षादयः विभज्यन्ते, विभक्ताः भवन्ति। तर्हि का कथा कण्ठताल्वादि विभागस्य इति भावः। तर्हि एतादृश बृहत् पर्वतानां विभागं कर्तुं शक्नुवन्ति, तदनन्तरं एतादृशवृक्षान् तत्र विभक्तुं शक्नुवन्ति। तर्हि किं कण्ठताल्वादि स्थाने लघु लघु अभिघातेन शब्दरूपेण परिणतुं न शक्नोति वा वायुः इति प्रश्नः। तर्हि वायोः तथा संयोगविभागः नास्ति इति कर्तुं सामर्थ्यं नास्ति इति वक्तव्यं नास्ति। तस्य अभिघातेन अर्थात् तत्र संयोगविभागाभ्यां सारवत्योऽपि मूर्तयः विभज्यन्ते। सारवत्योऽपि मूर्तयः विभज्यन्ते। यदि मूर्तीनाम् एवं विभजनं कर्तुं शक्नुवन्ति तर्हि किमर्थं काथा कण्ठताल्वादि विभागस्य इति भावः। वेगप्रचयधर्मणः इति तत्र अनिच् प्रत्ययान्तः शब्दः। तर्हि पश्यतु, स्पष्टमस्ति वेगप्रचयधर्मणः वायोः कारणसामर्थ्यात् सन्निपातात् संयोगात् सारवत्योऽपि मूर्तयः किं भवन्ति? पर्वतवृक्षादयः विभज्यन्ते इत्यर्थः। विभक्ताः भवन्ति इति अर्थात् तस्मिन् संयोगविभागसामर्थ्यम् अप्रतिगद्रव्यमस्ति चेदपि तत्र अस्ति इति आशयः। तेन तत्र कण्ठताल्वादिस्थानेषु किं भवति? अभिहतत्वेन तत्र वर्णादीनाम् उत्पत्तिः भवति इत्याशयः। यदि तावदेव तस्य विवरणम् अर्थात् वायोः एवं झञ्झावातरूपेण परिणमितुमपि शक्तिः अस्ति, महता वेगेन गन्तुमपि शक्तिः अस्ति। संयोगविभागैः पर्वतादीनां शिथिलीकरणं, भाषाणां विभजनं एतत् सर्वं समुद्रं यदा भूमिं समुद्रं कर्तुं शक्नोति, समुद्रं भूमिं कर्तुं शक्नोति, एतत् सर्वं शक्यते वायोः। तेन कारणेन संयोगविभागाः वायोः न इति भवतां पूर्वोक्तवादः न तिष्ठति इत्यर्थः। भवतां पूर्वपक्षं किम् आसीत्? वायु अप्रतिगद्रव्यमस्ति, तस्य संयोगविभागादिकं न भवति इति अस्ति। तस्य खण्डनम् अस्माभिः कृतं। वायोः संयोगविभागः भवति, तेन कारणेन पर्वतमपि शिथिलीकर्तुं शक्नोति, वृक्षान् विभक्तुं शक्नुवन्ति, भूमिं समुद्रं कर्तुं शक्नुवन्ति, समुद्रं भूमिं कर्तुं शक्नुवन्ति। सर्वविधसंयोगविभागसामर्थ्यं वायोः अस्ति।
तेन कारणेन वायु अभिघातेन कण्ठतालुवादिस्थानेषु वायु अभिघातेन शब्दस्य उत्पत्तिः भवति इति निस्संशयम् इति तस्य आशयः। तावदेव वक्तव्यमस्ति। पठामः, पठित्वा अग्रे गच्छामः। तस्य कारणसामर्थ्यात् वेगप्रचयधर्मणः सन्निपाताद् विभज्यन्ते सार्वत्योऽपि मूर्तयः। अग्रिमकारिका अणवसर्वशक्तित्वात् भेदसंसर्गवृत्तयः छायातपतमः शब्द भावेन परिणामिनः अणवसर्वशक्तित्वात् भेदसंसर्गवृत्तयः छायातपतमः शब्द भावेन परिणामिनः अत्र द्वितीयं मतम् उपस्थापयति अनया कारिकया अनन्तरम् अग्रिमकारिकया च। अणोः शब्दः परिणतः इति जैन सिद्धान्तम् उपस्थापयति। जैनानां मतमस्ति यत् अणुवादिनः ते जैनाः अणुवादिनः। तत्र जैनाभिमताम् अणूनां शब्दभावापत्तिम् आह इति जैनानां मतमेतत्। तेषां कथं भवति, तेषां कथं सङ्कल्पः, तेषां सिद्धान्तः कः इति वयं पश्यामः। अणवः सर्वशक्तित्वात् भेदसंसर्गवृत्तयः छायातपतमः शब्दभावेन छाया आतप तम शब्दभावेन परिणामिनः भवन्ति इति अस्माभिः योजनीयं भवति। तत्र अणवः सर्वशक्तित्वात् भेदसंसर्गवृत्तयः छाया आतप तम शब्दभावेन एकं पदमस्ति। छाया आतप तम शब्दभावेन इति एकं पदं, परिणामिनः इति अपरं पदमस्ति। तत्र एवमस्ति, अणूनां सर्वकार्यजननशक्तिरस्ति इति कल्पना अस्ति जैनानाम्। अणोः सर्वकार्यजनकत्वम् अस्ति, अर्थात् सर्वकार्यजननशक्तिमत्वम् अस्ति। कुत्र? अणोः इति। सर्वशक्तित्वात् इत्युक्ते सर्वकार्यजननशक्तित्वात् इत्यर्थः। अणवः अर्थात् सर्वशक्तित्वात् सर्वकार्याणि अपि उत्पादयितुं तेषां सामर्थ्यम् अस्ति अणूनां। सर्वशक्तित्वात् इति। तस्मादेव सर्वेषामपि पदार्थानां मूलं घटकम् अस्ति अणुः इति तेषां वादः। मूलघटकः कस्यापि वस्तोः मैक्रो इति अत्यन्तं सूक्ष्मरूपेण मूलघटकः किं भवति? अणुः इति तेषां वादः। तस्मिन् अणौ अनन्तशक्तिविशेषः अस्ति इति ते चिन्तयन्ति।
अत्यंत शक्तियुक्तम् अस्ति तत्। तर्हि जैनानां विचाराः अणोः सर्वकार्यजननशक्तिमत्वम् अस्ति। सर्व पदार्थानां मूलघटकः अस्ति, मूलभागः अस्ति अणुः। तस्मिन् अणौ अनन्तः शक्तिविशेषः अन्तर्भूतः अस्ति इति सामान्यतः जैनानां विचारः। तद् मनसि निधाय तदेव उक्तं सर्वशक्तित्वात् इति। तदेव सर्वशक्त्वात् इत्यस्य आशयः। सर्वशक्तित्वात्। परमाणु इति वस्तुतः एकमस्ति। तर्हि तस्मिन् विषये वदति भेदसंसर्गवृत्तयः। तर्हि तत्र एवमस्ति, परमाणु वस्तुतः एकमस्ति। तस्य कथं छाया, आतप इत्यादि रूपेण परिणामः भवितुमर्हति इति प्रश्नः। परमाणु आत्यन्तिकरूपेण एकमस्ति। तर्हि एकपरमाणु कथं छायारूपेण, आतपरूपेण, तमोरूपेण, शब्दरूपेण परिणतः भवति इति प्रश्नः। तस्य प्रश्नस्य उत्तरमस्ति, परमाणु एकमस्ति चेदपि तस्मिन् भिन्न भिन्न शक्तयः सन्ति। तस्मिन् भिन्न भिन्न शक्तयः तत्र सन्ति इत्यर्थः। तेन कारणेन स अणुः छाया इत्यादि रूपेण भासते। वस्तुतः यदि वयं मूलरूपेण चिन्तयामः तर्हि तेषां मतम् एवमस्ति, छाया वा भवतु, आतपः भवतु, सर्वं शब्दः एव अस्ति। शब्दः सर्वव्यापी अस्ति, सर्वव्यवहारहेतुः च अस्ति। शब्दभावनां विना अस्मिन् ब्रह्माण्डे किमपि न भवति इति अस्ति। अस्मिन् ब्रह्माण्डे एव किमपि शब्दानां विना किमपि न भवति इति तत्र तेषां मतमस्ति। तर्हि तस्मात् किमस्ति, भेदसंसर्गवृत्तयः सन्ति एते अणवः। शब्द सर्वशक्तित्वात् भेदसंसर्गवृत्तयः अणवः किं भवति, छायातपतमशब्दभावेन परिणामिनः इति। तत्र एवमस्ति, वैशेषिकाणां सिद्धान्तानुसारं ते चतुर्विध परमाणोः विवरणं कुर्वन्ति। चतुर्प्रकारः परमाणवः सन्ति इति तेषां मतं। किं किम्? एकं तु पार्थिवं, तदनन्तरं पुनः तैजसं, तदनन्तरं पुनः पार्थिवं, तैजसम्, आप्यं, वायव्यं। तत्र चतुर्प्रकार परमाणवः सन्ति इति तेषां मतं। पार्थिवम् एकम्, अपरं तु तैजसं, तृतीयं तु आप्यं, चतुर्थं तु वायव्यं। तर्हि वायव्य परमाणोः शब्दरूपेण परिणतिः भवति इति तेषां विचारः। अर्थात् वायव्यपरमाणोः किं भवति, शब्दरूपेण परिणतिः भवति इति। तर्हि वैशेषिकाणां मते, एतत् तु जैनानां न, वैशेषिकाणां मते चतुर्प्रकार परमाणु, पार्थिवं, तैजसम्, आप्यं, वायव्यं। कारण वैशेषिकाः अपि अणुवादिनः। तर्हि पार्थिवं, तैजसम्, आप्यं, वायव्यम् इति तत्र वायव्यपरमाणु शब्दरूपेण परिणमते इति तेषां सिद्धान्तः। सांख्यानां सिद्धान्ते किञ्चित् भिन्नमस्ति। पञ्चतन्मात्रा इति तेषां मतम्। पंचभूतेषु वर्तमानाः पंचतन्मात्राः सन्ति इति एव। रूपतन्मात्रं, रसतन्मात्रं, गन्धतन्मात्रं,
तदनन्तरं स्पर्श तन्मात्रा शब्द तन्मात्रा इति तेषाम् एवं विचारः। तन्मात्रा इति अणु, तन्मात्रा इति अणु। तत्र एतानेव रूपपरमाणवः, रसपरमाणवः, गन्धपरमाणवः, स्पर्शपरमाणवः, शब्दपरमाणवः इति उच्यन्ते। इति एतत् सर्वं भिन्न भिन्न मतेषु एवमस्ति। तर्हि जैनानाम् एकः विचारः, सांख्यानाम् अपरः विचारः, वैशेषिकानाम् अपरः विचारः, अर्थात् परमाणुविषये। तर्हि अन्ततो गत्वा किं भवति? एतेषाम् अन्ततो गत्वा कारिकायाः आशयः कः? सर्वशक्तित्वात्, तत्र सर्वशक्तिः तु अस्ति एव, सर्वशक्तित्वात् भेदसंसर्गवृत्तयः अणवः। भेदसंसर्गवृत्तयः इत्युक्ते संयोगविभागादीन् कर्तुं समर्थाः परमाणवः। संयोगविभागादीनां जनकत्वं तत्र अस्ति। सर्वशक्तिमत्वम् अस्ति। तत्र सर्वशक्तिमत्वम् अस्ति इति कृत्वा तत्र किं भवितुमर्हति? तत्र एतत् सर्वं संयोगविभागादिकम् उत्पादयितुं तस्य सामर्थ्यम् अस्ति। तादृशपरमाणवः किं भवति? छाया, आतप, तम, शब्दभावेन एवं भिन्न भिन्न रूपेण। कथं कथं? तत्र मेघरूपेण, छायारूपेण मेघरूपेण भवति, आतपरूपेण भवति, तत्र किं प्रकाशः आतपरूपेण भवति, तमोरूपेण भवति, अन्धकाररूपेण भवति, शब्दभावेन अपि भवितुमर्हति। एवमेवं ते अणवः परिणामिनः भवन्ति इत्यर्थः। तेषाम् एवं परिणामः भवति इत्यर्थः। तदेव तत्र कारिकायाः आशयः। अणुः शब्दरूपेण परिणमते इति तत्र विषयः। तर्हि एतत् मतं केषां केषाम् अस्ति? जिनानामस्ति, जैनवादिनामस्ति, सांख्यानामस्ति, वैशेषिकानामपि अस्ति। तर्हि अणुः शब्दरूपेण परिणतः भवति। सर्वशक्तित्वात् भेदसंसर्गवृत्तयः अणवः छाया, आतप, तमशब्दभावेन परिणामिनः भवन्ति इति तत्र कारिकायाः परिणामिनः भवन्ति। भवन्ति इति तत्र नास्ति, भवन्ति इति अस्माभिः तत्र अध्याहारः करणीयः। यदि अध्याहारं कुर्मः चेत् तत्र तस्य अर्थः पूर्णः भवति इति आशयः। पश्यामि तावदेव तस्य विवरणमस्ति। वयम् एकवारं पठामः। अणवः सर्वशक्तित्वात् भेदसंसर्गवृत्तयः छायातपतमः शब्द भावेन परिणामिनः एकनिमेषः।